नमः। भगवते श्री सत्यनारायणाय नमः। भगवते श्री सत्यनारायणाय नमः। प्रसाद वाला अथी ले तो बर्तन बम हाथ पर उठा के हौ आओ प्रसाद वाला। दीदी के देखते। हजर तो आगो से तू बैस ले, काका लग, काका लग बैस। ओम ओम द्वितीयं वस्तु द्वितीयं वस्तु गोविंद गोविन्द तुभ्यमेव तद्मेव समर्पितं समर्पितं गृहान् गृहान् सुमुखो सुमुखो भुक्त्वा भुक्त्वा प्रसीद प्रसीद पुरुषोत्तमं पुरुषोत्तमं इदमपुं इदमपुं नैवेद्यं नैवेद्यं ओम ओम भगवते श्री सत्यनारायणाय नमः। भगवते श्री सत्यनारायणाय सब देखियौ ने नमः। जल दऽ भगवान के प्रसाद के बर्तन भगवान आगू में ओकर कनि स्टाइल झुका सब देबै। देखऽ ने, करू करू करू। नीक बात बेटा। रख दे ओते के। एहि कात चलि अबैत कनी। जल ले एतानि पीठ पर सट एतानि सगुर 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 सतंडुल सतंडुल नैवेद्यानि नैवेद्यानि ओम ओम भगवते श्री सत्यनारायणाय नमः। भगवते श्री सत्यनारायणाय नमः। फेर ले जल एतानि एतानि ससित ससित दधि दधि चिप्टान्नानि चिप्टानानि ओम ओम भगवते श्री सत्यनारायणाय नमः। भगवते श्री सत्यनारायणाय नमः। फेर ले इदं इदं सुपक्वं सुपक् कदली फलानि कदलीफलानि ओम ओम भगवते श्री सत्यनारायणाय नमः। भगवते श्री सत्यनारायणाय नमः। फेर ले जल एतानि एतानि नाना फलानि ओम भगवते श्री सत्यनारायणाय नमः। भगवते श्री सत्यनारायणाय फेर नमः। जल ले हिमाचमन्यम ओम भगवते श्री सत्यनारायणाय भगवते श्री नमः। सत्यनारायणाय फेर ले जल एतानि एतानि सपुक ताम्बूलानि ताम्बूलानि ओम भगवते श्री सत्यनारायणाय नमः। भगवते श्री फेर जल ले सत्यनारायणाय हिमाचमन्यम हिमाचमन्यम ओम भगवते श्री सत्यनारायणाय नमः। भगवते श्री सत्यनारायणाय एकटा फूल ले हाथ के दुनू हाथे कॉल जोड़ पर ओम ओम अमोघम अमोघम पुंडरीकाक्षं पुंडरीकाक्षं नरसिंहं नरसिंहं दैत्यसूदनं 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 ऋषिकेशं ऋषिकेशं जगन्नाथं जगन्नाथं वागीशं वागीशं वरदायकं वरदायकं गुणत्रयं गुणत्रयं गुणातीतं गुणातीतं गोविन्दं गोविन्दं गरुडध्वजं गरुडध्वजं जनार्दनं जनानन्दं जनानन्दं जानकी जानकी वल्लभं वल्लभं जयं जयं प्रणमामि प्रणमामि सदा सत्य सदा सत्य नारायण नारायण ततः परं ततः परं दुर्गमे दुर्गमे दिग्मे दिग्मे घोरे घोरे शत्रुधि शत्रुधि अर्पीणिते अर्पीणिते निर्वापस्तु निर्वापस्तु तुष्टेकु तुष्टेकु कथालेखक कथानेक जग्भयं जग्भयं नामानि नामानि नेतानि नेतानि संकीर्त्य संकीर्त्य ईप्सितं ईप्सितं धर्मापुनात् धर्मापुनात् सत्यनारायणं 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 देवं वन्देऽहं वन्देऽहं कामदं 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 प्रभुं प्रभुं लीलयाचः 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 ततं विश्वं ततं विश्वं येन तस्मै येन तस्मै नमो नमः नमो नमः। एकपुष्पाञ्जलिः एकपुष्पाञ्जलिः। ॐ भगवते श्री सत्यनारायणाय नमः। ओम भगवते श्री सत्यनारायणाय नमः। फिर ले ॐ ओम अमोघं माँ, ओ छोरा के ध्यान देखी। नरसिंहं नरसिंहं दैत्यसूदनं दैत्यसूदनं ऋषिकेशं ऋषिकेशं जगन्नाथं जगन्नाथं वागीशं वागीशं वरदायकं वरदायकं गुणत्रयं गुणत्रयं गुणातीतं गुणातीतं गोविन्दं गोविन्दं गरुडध्वजं जनार्दनं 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 जनानन्दं जनानन्दं जानकी जानकी वल्लभं वल्लभं जयं जयं प्रणमामि प्रणमामि सदा सत्य सदा सत्य नारायण नारायण मतः परं मतः परं दुर्गमे दुर्गमे दिग्मे दिग्मे घोरे घोरे शत्रुभे शत्रुभे परिपीडिते परिपीडिते निर्धापस्तु निर्धापस्तु तुष्टेकु तुष्टेकु तथा लेखक तथा लेखक यद्भयं यद्भयं नामानि नामानि नेतानि नेतानि संकीर्त्य संकीर्त्य ईप्सितं ईप्सितं फलमापुनात् फलमापुनात् सत्यनारायणं सत्यनारायणं देवं देवं वन्देऽहं वन्देऽहं कामदं कामदं प्रभुं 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 लीलयाचः लीलयाचः ततं विश्वं ततं विश्वं येन तस्मै येन तस्मै नमो नमः नमो नमः। एकपुष्पाञ्जलिः एकपुष्पाञ्जलिः। ॐ भगवते श्री सत्यनारायणाय नमः। भगवते श्री सत्यनारायणाय नमः। ॐ अमोघं पुण्डरीकाक्षं नरसिंहं नरसिंहं दैत्यसूदनं दैत्यसूदनं ऋषिकेशं ऋषिकेशं जगन्नाथं जगन्नाथं वागीशं वागीशं वरदायकं वरदायकं गुणत्रयं गुणत्रयं गुणातीतं गुणातीतं गोविन्दं गोविन्दं गरुडध्वजं गरुडध्वजं जनार्दनं जनार्दनं जनानन्दं जनानन्दं जानकी जानकी वल्लभं वल्लभं जयं जयं प्रणमामि प्रणमामि सदा सत्य सदा सत्य नारायण नारायण मतः परं मतः परं दुर्गमे दुर्गमे दिग्मे दिग्मे घोरे घोरे शत्रुभे शत्रुभे परिपीडिते परिपीडिते धापस्तु। विविधापस्तु विविधापस्तु तुष्टेषु तुष्टेषु तथा लेखक तथा लेखक यद्वयं यद्वयं नामानि नामानि नेतानि नेतानि संकीर्त्य संकीर्त्य ईप्सितं ईप्सितं पद्मापुनाथ पद्मापुनाथ सत्यनारायणं सत्यनारायणं देवं देवं वन्देहं वन्देहं कामदं प्रभुं प्रभुं लीलया लीलया च च तं विश्वं ततं विश्वं येन तस्मै येन तस्मै नमो नमः। नमो नमः। एक पुष्पाञ्जलि। पैरों के खींच दै छी। भगवते श्री सत्यनारायणाय नमः। भगवते श्री सत्यनारायणाय नमः। मामा। एखन भगवान पूजा। अच्छा फिर। ओम भूर्भुवः स्वः ओम भूर्भुवः षोडश षोडश मातृकेभ्यो नमः। मातृकेभ्यो नमः। जल एतान् वाद्या एतान् वाद्या आत्मनि स्नाने स्नाने उल्लासमन्या ओम षोडश मातृकाभ्यां नमः। मातृकाभ्यां नमः। तनलेमं लेपनम् ओम षोडश मातृकाभ्यां नमः। ओम षोडश मातृकाभ्यां नमः। अक्षतलेदम् अक्षतम् अक्षतम् ओम षोडश एहि तरफ मामी। षोडश मातृकाभ्यां एहि नमः। मूल्येतान् तेठू बाबा बार बार। ओम षोडश मातृकाभ्यां नमः। षोडश मातृकाभ्यां नमः। दिव्यलेतान् दृक्पादलान् एतान् पुष्पादलान् ओम षोडश मातृकाभ्यां नमः। षोडश मातृकाभ्यां नमः। तुलसीलेतान् तुलसीपत्राणि एतानि तुलसीपत्राणि ओम षोडश मातृकाभ्यां नमः। षोडश मातृकाभ्यां नमः। जलेतान्।